ऊर्जस्वती पयसा बिन्दमाना सा बाला मेधा सुप्रतीता विशन्ता मयि मेधा मयि प्रजा मय्यग्निस्तेजो ददातु मयि मेधा मयि प्रजा मयि इन्द्रियं ददातु मयि मेधा मयि प्रजा मयि सूर्यो राजो ददातु ॐ हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ॐ यश्चन्दसा वृषभो विश्वरूपः छन्दो द्योतमिताः सम्बभूव समेतो मेधयाः स्पृणोतु अमितस्य देवदारको भूयासम् शरीरं देवि दर्शनम् जिह्वा मे मधुमत्तमा कर्णाभ्याम् भूरि विश्रवम् ब्रह्मणः कोशोऽसि मेधया पीता श्रुतम् मे गोपाय आवहन्ति वितम्भाना पूर्वाणा क्षीरमात्मनः वासातुं सिममगामश्च अन्नपाने च सर्वदा ततो मे श्रियमामः गोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा रमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोजने सानि स्वाहा श्रेयाम्रस्य सोसानि स्वाहा कल्पावरप्रविशानि स्वाहा समावरप्रविश स्वाहा तस्मिन् सहस्रशाखे निलगावद्वैविजे स्वाहा यदा प्रभृतायन्ति यथा मासामहर्धरम् एवं मा ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिदेशोऽसि प्रमापाहि प्रमापद्य स्वाहा ॐ नमः सिद्धिविनायकाय अन्नपाने च सर्वदा ततो मे श्रियमावः लोमशाम् अशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा विमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा प्रमायन्तु ब्रह्मचारिणः स्वाहा शमायन्तु ब्रह्मचारिणः स्वाहा यशोजने